तर्हि तत्र किमुक्तं पौरशाला इति भवति पौरशाला तर्हि पौरशाला इति पौरशालः सुप्रत्यये ऋते विसर्गे पौरशाला इत्युक्ते पूर्वशालायां पूर्वशालायां भवः इत्यर्थे तत्र पौरशालः इति रूपं भवति असंज्ञायां किम् इति प्रश्नः सूत्रे दलप्रयोजनं प्रतिपादयति अस्मिन् सूत्रे असंज्ञायां इति पदस्य तत्र तत्र वैशिष्ट्यं किम् अस्ति इति प्रश्नः तर्हि तत्र उक्तं किमस्ति तत्र पौरशालाया संज्ञाभूतायाः प्रकृतेः मा भूत् इति यदि प्रकृति प्रकृति संज्ञाभूतमस्ति अर्थात् कस्यचित् ग्रामस्य नाम भवति चेत् तत्र अयं नियमः न भवति तत्र न भवति तदेव तत्र पूर्वेषु कामशम्यां भवः इति उदाहरणं प्रत्युदाहरणं किमस्ति पूर्वेषु कामशमी इति कस्यचित् नगरस्य नाम अस्ति संज्ञा अस्ति पूर्वेषु कामशमीति किं भवति पूर्वेषु कामशमिति शमीति पूर्वेषु कामशमः इति पूर्वीय इषु कामशम यदा वयम् ईस्ट् नाग्पूर् वेस्ट् नाग्पूर् इत्यादिकं वदामः तद्वत् पूर्व इषु कामशमी इति पूर्वीय इषु कामशमी पूर्वेषु कामशमी इषु कामशमी इति नगरस्य नाम पूर्वय इति पूर्वेषु कामशमी इति नगरस्य नाम तर्हि तत्र तत्र पूर्वशब्दः अस्ति दिग्वाचकशब्दः परन्तु तत्र दिग्वाचकशब्दः अस्ति चेदपि तत्र किम् अस्ति तत्र संज्ञार्थे अस्ति पूर्वेषु कामशमी इति तत्र तत्र अर्थः संज्ञा अस्ति तेन कारणेन तत्र किं न भवति अत्र तु ञप्रत्ययः न भवति अत्र अण् प्रत्ययः भवति अण् प्रत्ययो भूत्वा पूर्वेषु कामशमः इति तत्र पूर्वैषु कामशमः इति रूपं भवति पूर्वैषु कामशमः इति तत्र किमस्ति पूर्व पूर्व इति तत्सर्वं समानमेव भवति पुंवद्भावः भवति तदनन्तरं पूर्वेषु तत्र उत्तरपदवृद्धिरपि भवति पूर्वा इषु कामशमि पूर्वा इषु कामशमि पुंवद्भावः भवति चेत् पूर्व इति ह्रस्वः भवति इषु कामशमि इषु कामशमि इति इषु कामशमः इति भवति तत्र अण् प्रत्ययः भवति चेत् अण् इषु कामशमि अण् पूर्वा इषु कामशमि अण् पूर्वा इति तत्र पुंवद्भावः भवति चेत् पूर्व इषु कामशमि अण् पूर्व इषु कामशमि अण् अस्तु पूर्वेषु कामशम्यां भवः इत्यर्थे अण् प्रत्ययः गुणसन्ति पूर्वेषु कामशमि पूर्व इषु कामशमि अ गुणे पूर्वेषु कामशमि अ प्राचां ग्रामनगराणाम् इति एकं वार्तिकं सूत्रमस्ति तत् सूत्रम् अग्रे वयं पठिष्यामः सूत्रसङ्ख्या अस्ति चतुर्दशशतम् प्राचां ग्रामनगराणाम् इति अस्ति तत्र अस्ति दत्तमस्ति पश्यतु प्राचां ग्रामनगराणाम् इति सूत्रेण तत्र किं भवति तत्र पदद्वयं किं किम् अस्ति पूर्वशब्दः अपि अस्ति अनन्तरं तत्र इषु कामशमि इत्यपि भवति तर्हि उत्तरपदस्य किं भवति उत्तरपदस्य वृद्धिः भवति तर्हि उत्तरपदस्य वृद्धिः भवति चेत् पूर्वेषु कामशमि इति एकारस्य स्थाने वृद्धिः भवति तर्हि किं भवति पूर्वैषु कामशम इति रूपं भवति
पूर्वैषु कामशम इति पूर्वैषु कामशम प्रत्ययमादेशे पूर्वरूपे पूर्वैषु कामशमः इति उत्तरपदवृद्धि पूर्वैषु कामशम इति प्राचां ग्राम नगराणाम् इति सूत्रं वयं क्रमशः अग्रे पठामः चतुर्दशशततम सूत्रमस्ति यदा समये वयं तत्र पठितुं शक्नुमः अग्रिमं सूत्रं मद्रेभ्यो अन्य इति सूत्र मद्रेभ्यो अन्य अग्रिमं सूत्रं मद्रेभ्यो अन्य मद्रेभ्यः अन्य इति द्विपदं सूत्रं मद्रेभ्यः अन्य इति द्विपदं सूत्रं दिक्पूर्वपदात् इति अनुवर्तते अत्र पूर्वसूत्रात् दिक्पूर्वपदात् इति अनुवर्तते शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परस्य इति अधिकाराः दिक्पूर्वपदात् इति तत्र अनुवृत्ति दिक्पूर्वपदात् मद्रशब्दाद् अन्य इत्यर्थः दिक्पूर्वपदाद् मद्रशब्दाद् अन्य इत्यर्थः दिक्पूर्वपदमस्ति तस्मात् मद्रशब्दः भवति दिक्पूर्वपदाद् मद्रशब्दाद् तत्र भवः इत्यर्थे अन्यप्रत्ययः स्यात् इत्यर्थः दिक्पूर्वपदाद् मद्रशब्दाद् तत्र भवः इत्यर्थे अन्यप्रत्ययः स्यात् तर्हि किम् उदाहरणमस्ति दिशो अमद्राणाम् इति मद्रपर्युदासाद् आदिवृद्धिः तत्र मद्रशब्दस्य यदा प्रयोगः भवति तत्र सूत्रमस्ति 1399 इति सूत्रमस्ति 1399 मध्ये किम् उक्तमस्ति इति एकवारं पश्यामः दिशो अमद्राणाम् इति सूत्रमस्ति दिशा दिग्वाचकाद् जनपदवाचिनः वृद्धिः इति अस्ति तत्र दिग्वाचकात् जनपदवाचिनः वृद्धिः इति अस्ति परन्तु तत्र मद्रशब्दं त्यक्त्वा तेन किं भवति पूर्वपञ्चाल इति दिग्वाचकपञ्चालशब्दस्य तत्र वृद्धिः भवति पाञ्चाल इति परन्तु अत्र किमस्ति मद्रशब्दः अस्ति मद्रशब्दस्य पर्युदासः अस्ति मद्रपर्युदासात् इत्युक्ते दिशो अयं दिशावाचकशब्दस्य वृद्धिनियमः मद्रशब्दं त्यक्त्वा अस्ति तत्र मद्रपर्युदासः अस्ति अमद्राणाम् इति अमद्राणाम् इति मद्रपर्युदासात् आदिवृद्धिः तर्हि मद्रशब्दस्य वृद्धिः न भवति यदि अन्यथा तु भवति यदा दिशो अमद्राणाम् इति सूत्रेण दिग्वाचकात् जनपदवाचिनः वृद्धिः भवति यदा उदाहरणं पूर्वपञ्चालक इति शब्दः पूर्वपञ्चालक पूर्वपञ्चालक इत्यस्य दिशो अमद्राणाम् इति सूत्रेण तत्र पञ्चालशब्दस्य वृद्धिः भवति पूर्वपाञ्चालक इति शब्दः भवति परन्तु तत्र मद्रपर्युदासः मद्रशब्दं विना इति अस्ति अमद्रेभ्यः इति अमद्र इति अस्ति तत्र दिशो अमद्राणाम् इति दिशो अमद्राणाम् इति अस्ति इति मद्रपर्युदासात्
आदिवृत्तिः तेन किं भवति पूर्वमद्रदेशे जातः इत्यर्थे पौर्वमद्रः इति प्रयोगः कथं भवति पौर्वमद्रः पौर्वमद्रः इति मद्रजनपदः तत्र मद्रजनपदं नाम विशालं जनपदं तस्य भागद्वयं पौर्वमद्र अनन्तरम् आपरमद्र इति एकस्यैव नगरस्य भागद्वयं बृहत् नगरमस्ति तेन कारणेन क्रमशः यदा पूर्वजनपदे ये निवसन्ति ते पौर्वमद्राः उत्तरपदे उत्तर अपरत्र ये निवसन्ति ते आपरमद्र इदानीं स्याल्कोट् इति उच्यते तत्सर्वं तत्र भवति एतत् सर्वं पञ्जाब प्रदेशे अस्ति पूर्वमद्रः उत्तर एतत् सर्वं तत्र अस्ति चनाव इति नदी अस्ति जलम इति नदी अस्ति तस्य पार्श्वे प्रदेशः मद्रदेशः मद्रनरेशः इत्यादिकं महाभारते एतेषाम् अस्ति मद्रनरेशः इति सर्वं तत्र भवति महाभारते तर्हि पौर्वमद्रः इति तत्र कथं भवति पूर्वमद्र पूर्वेषु मद्रेषु भवः इति पूर्वेषु मद्रेषु भवः इत्यर्थे पूर्वमद्र अन्य प्रत्ययः पूर्वमद्र अन्य पूर्वमद्र अन्य पूर्वेषु मद्रेषु भवः इत्यर्थे पूर्वमद्र शब्दाद् अन्य प्रत्ययः यकारस्य संज्ञालोपः पूर्वमद्र आ आदिवृद्धि पौर्वमद्र यस्यति च इति अकारलोपः पौर्वमद्र आ पौर्वमद्र सुप्रत्यय अमादेशे पूर्वोक्तम् अपरेषु मद्रेषु भवः इति पश्चिमभागः इत्यर्थे अपरेषु भागेषु अपरेषु भागेषु भवः इति पूर्वेषु मद्रेषु इति अभवत् तर्हि अपरेषु मद्रेषु भवः अपरेषु मद्रेषु भवः इति अपरेषु मद्रेषु भवः इत्यर्थे तत्र अपमद्र इति शब्दाद् अन्यप्रत्ययः अपरमद्र अपरमद्र इति शब्दाद् अन्यप्रत्ययः अपरमद्र इति शब्दाद् अन्यप्रत्ययः अपरमद्र आदिवृद्धि आपरमद्र आपरमद्र सुप्रत्यये ऋत्विसर्गे आपरमद्रः इति अग्रिमं सूत्रम् उदीच्य ग्रामाच्च बह्वचो अन्दोदात्तादिति सूत्रम् उदीच्य ग्रामाच्च बह्वचः अन्दोदात्तात् इति किमस्ति उदीच्य ग्रामाच्च उदीच्य ग्रामात् उदीच्य ग्रामात् च बह्वचः अन्दोदात्तादिति पदच्छेदः उदीच्य ग्रामात् च बह्वचः अन्दोदात्तात् इति तत्र चतुष्पदं सूत्रम् अन्य इति पूर्वसूत्रात् अनुवर्तते अन्य इति अनुवर्तते मद्रेभ्यो अन्य इति सूत्रात् अन्य इति अनुवर्तते शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वं तत्र यथापूर्वम् अधिकाराः तत्र सूत्रांश सूत्रार्थः किं भवति स्पष्टमस्ति उदीच्य ग्रामवाची शब्दः उदीच्य ग्राम उत्तरदेशे उत्तरदेशे यः ग्रामः भवति सः उदीच्य ग्रामः तर्हि उदीच्य ग्रामात्
अनन्तरं बह्वच् तस्य ग्रामवाचकशब्दे अच् बह्वच् भवति अर्थात् त्रि अच् वा अथवा तदुपि अधिकं भवति तादृशः शब्दः बह्वच् शब्दः उदीच्य ग्रामवाचकः उदीच्य ग्रामवाचकः स्यात् उदीच्य ग्राम अनेक स्वरयुक्त अन्दोदात्त उदीच्य ग्रामवाचक प्रातिपदिकात् किं भवति तत्र भवः इत्यर्थे शैक्षिक अन्य प्रत्ययः भवति इत्यर्थः अन्य प्रत्ययः भवति इत्यर्थः पुनरेकवारं वदामि तत्र किं किमस्ति तत्र पुनरेकवारं वदामि बह्वच् युक्त अथवा बहुस्वरवर्णयुक्त अन्धोदात्त पुनः किमस्ति उदीच्य ग्रामवाचकात् प्रातिपदिकात् ग्राम तत्र भवम् इत्यर्थे किं भवति तत्र अन्यप्रत्ययः भवति इत्यर्थः उदाहरणं किमस्ति शैवपुरम् इति उदाहरणं शैवपुरम् इति उदाहरणं शिवपुरो नाम कश्चन ग्रामः उदीच्य ग्रामः तस्य अन्तिमवर्णः अन्तोदात्तः अस्ति बह्वच् अस्ति तत्र शिवपुरम् इत्यत्र शिवपुर इति चत्वारः स्वराः सन्ति तेन कारणेन बह्वच् इति अस्ति तर्हि शिवपुरशब्दः शिवस्य पुरम् इति अस्ति शिवस्य पुरं शिवपुरम् इति षष्ठी समासः तेन कारणेन शिवपुरम् इति शब्दः अन्धोदात्तशब्दः समासस्य इति एकं सूत्रमस्ति षष्ठे अध्याये प्रथमपादे समासस्य इति सूत्रं तेन सूत्रेण अन्धोदात्तत्वं तस्य शिवपुरशब्दस्य अन्धोदात्तत्वं तर्हि बह्वच् अस्ति अन्धोदात्तः अस्ति उदीच्य ग्रामः एषः औतरायिकग्रामः अस्ति तेन कारणेन उत्तर तत्र अस्ति तु पश्यतु तत्र उत्तर उत्तर तत्र तत्र मनोरमायामपि अस्ति किं मनोरमायाम् उक्तमस्ति इति पश्यामि उत्तरदेशे शिवपुरं नाम ग्रामविशेषः तत्र भवम् इत्यर्थः समासस्य अन्त्योद समासस्य इति अन्तोदात्तः शिवपुरशब्दः समासस्य इति सूत्रं समासस्य इति अन्तोदात्तः शिवपुरशब्दः तर्हि तेन किं भवति शिवपुरशब्दात् अन्यप्रत्ययः भवति यकारः इति भवति शिवपुर आ शिवपुर आ शिवपुर आ शैवपुर इति भवति शैवपुरम् इति भवति शैवपुरम् प्रश्नः मनोरमायां दलप्रयोजनं कौमुद्यां नास्ति परन्तु दलप्रयोजनं बालमनोरमायाम् अस्ति बह्वचः किम् इति अत्र बह्वच इति दलप्रयोजनं किं तर्हि तत्र अपरग्रामस्य विवरणं करोति पश्यतु ध्वजी नाम उत्तरदेशे ग्रामविशेषः ध्वजी इति कश्चन ग्रामः पश्यतु ध्वजी इत्यत्र द्व्यच् अस्ति बह्वच् नास्ति द्व्यच् अस्ति अर्थात् किं द्व इति अकारः जि इति इकारः केवलं स्वरद्वयं बहुस्वरः नास्ति बहुस्वराः न सन्ति तेन कारणेन तत्र किं न भवति तत्र भवः इत्यर्थे अज्ञप्रत्ययः न भवति तत्र अण्प्रत्ययः भवति ध्वाजः इति रूपं भवति रूपे भेदः न भवति रूपे तु समानमेव भवति स्वरभेदः भवति अन्धोदात्तात् किम् इति प्रश्नः तर्हि अन्धोदात्तशब्दः भवति चेत् किमर्थं न तत्रापि उक्तं शार्कराधानम् इति कश्चन नगरमस्ति शार्कराधानं कृदुत्तरप्रकृतिस्वरेण
लित्स्वरस्यैव अवस्थानात् मध्योदात्तः अयम्। अहम् एतत् पूर्णं विवरणं न करोमि, केवलम् एतत् जानातु शर्कराधानम् इति मध्योदात्तः शब्दः, अन्तोदात्तत्वं नास्ति। मध्योदात्तः इति कृत्वा तत्र अन्यप्रत्ययः, अनेन अस्य सूत्रस्य प्रवृत्तिः न स्यात् इति शर्कराधानम् इति। सोपि शर्कराधानं नाम नगरमस्ति, शर्कराधाननगरमस्ति, शर्कराधाननगरम् इति अर्थे तस्मात् तत्र भवम् इत्यर्थे शर्कराधानम् इति। तर्हि एवं बह्वच् इति दलप्रयोजनम्, अनन्तरम् अन्तोदात्तात् किम् इति दलप्रयोजनं च मनोरमायां प्रतिपादितमस्ति इति कृत्वा तत्र अग्रिमं सूत्रमस्ति प्रस्थोत्तरपद फलद्यादिकोपधाद् अण् इति अग्रिमं सूत्रम्। एतदपि सूत्रं वयं पश्यामः इदानीम्, अल्प लघु सूत्रमस्ति, एवम् अधिकविवरणं न आवश्यकम्। प्रस्थ इति उत्तरपदम्, प्रस्थोत्तरपदं किमस्ति, प्रस्थोत्तरपदं पुनः किमस्ति, प्रस्थोत्तरपदात् फलादिगणः अस्ति, फलादिगणः प्रस्थोत्तरपदात् फलादिभ्यश्च फलादिभ्यः फलाद्यादिभ्यः फलाद्यादिगणः फलाद्यादिभ्यः कोपधः, ककारः उपधायाम् अस्ति तेषां, कोपधः कोपधात् च अण् इत्यर्थः, कोपधात् च अण् इत्यर्थः, अण् प्रत्ययविधायकं सूत्रं। केभ्यः केभ्यः, प्रस्थ उत्तरपद फलद्यादि कोपधात् अण्, फलदिः आदिः येषाम् इति विग्रहः। फलदि इति शब्दः यद् आदौ भवति तादृशगणः अस्ति फलदिः आदिः येषाम् इति तत्र गणः। तस्मिन् गणे ये शब्दाः भवन्ति फलदि, परिषत्, रोमक, वाहीक, कलिकि, कलकीट, बहुकीट, जालकीट, कमलकीट, कमलकीकर, कमलभिदा इत्यादि इत्यादि शब्दाः तत्र भवन्ति। ते सर्वे शब्दाः फलादिगणपठितशब्दाः, तेभ्यः अपि अण्प्रत्ययः भवति, प्रस्तोत्तरपदादपि अण्प्रत्ययः भवति, कोपधात् च अण्प्रत्ययः भवति इति सूत्रस्य अर्थः, तत्र भवः इत्यर्थे। उदाहरणं माहिकि प्रस्थः, माहिकि प्रस्थः, माहिकि प्रस्थ नाम्नि ग्रामे भवः, माहिकि प्रस्थ नाम्नि नगरे भवः इत्यर्थे माहिकि प्रस्थ शब्दात् अ, माहिकि प्रस्थ शब्दात् अ अण्। तर्हि मूलशब्दः महिकि प्रस्थ अस्ति, महिकि प्रस्थ, क्षम्यता, महिकि प्रस्थ नाम्नि ग्रामे भवः, महिकि इति आदिवृद्धि भवति, माहिकि भवति, आदिवृद्धि भवति चेत् माहिकि भवति। तर्हि महिकि प्रस्थ नाम्नि ग्रामे भवः इत्यर्थे माहिकि प्रस्थ इति भवति, माहिकि प्रस्थ, तदेकम् उदाहरणम् आदिवृद्धि। पुनः फलति इति, फलति इति ग्रामः, फलति नाम्नि ग्रामे भवः, फलति नाम्नि ग्रामे भवः इत्यर्थे किं भवति, पालदः, पलदि आ आदिवृद्धि, पालदि आ यस्यति च इति कारलोपः, पालद् आ पालदि पालदः। कोपधः, ककारः उपधायाम् अस्ति इत्यस्य उदाहरणमस्ति, किम् अस्ति, निलीनको नाम ग्रामः, निलीनकः, तत्र ककारः उपधायाम् अस्ति, निलीनक
नीलीनक ककारः उभधायाम् अस्ति तर्हि नीलीनक ग्रामे नीलीनको नाम ग्रामे भवः इत्यर्थे किं भवति नैलीनकः आदिवृद्धि नी नैली भवति नैलीनक अनप्रत्यये नैलीनकः इति उक्तो नैलीनक नैलीनकः इति उक्तो अनप्रत्ययः एव एवम् अत्र एतत् परिहारः निरंजन